शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः।
ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः
अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ
वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः
अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ वसुर्वः सुमना सत्यः समात्मा संमितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। ॐ नमः इति।